कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवते दशमस्कन्धे अथ षोडशोऽध्यायः। श्रीशुक उवाच विलोक्य दूषितां कृष्णां कृष्णः कृष्णहीना विभुः तस्या विशुद्धिमन्विच्छन् सर्पं तमुदवाशयत्। राजोवाच कथमन्तर्जले गाधे न्यगृणाद् भगवान् हिं स वै बहुयुगावासं यथासीद्विप्रकथ्यताम्। ब्रह्मन् भगवतस्तस्य भूम्नः स्वच्छन्दवर्तिनः गोपालोदारचरितं प्रस्तप्येतामृतं जुषन्। श्रीशुक उवाच कालिन्द्यां कालीयस्यासीत् धृतः कश्चिद्विषाग्निना श्रप्यमाणपया यस्मिन् पतन्त्योपरिगा खगा। विप्रुष्मता विशोदोर्मि मारुतेना विमर्शिताः म्रियन्ते तीरगायस्य प्राणिनः स्थिरजङ्गमाः। तं चण्डवेगविषवीर्यमवेक्षतेन दुष्टां नदीं च खलसंयमनावतारः। कृष्णः कदम्बमधिरुह्यततोऽतितुङ्गम् आस्फोट्यगाढरशनोऽन्यपतद्विशोदे। सर्पहृदपुरुषसारनिपातवेग सङ्क्षोभितो रगविशोत्सवसिताम्बुराशिः पर्यक्लुतो विषकषाय विभीषणोर्मि धावन् धनुषतमनन्तबलस्य किं तत्। तस्य हृदये विहरतो भुजदण्डघूर्ण वार्घोषमङ्गवरवारणवेक्रमस्य। आश्रुत्य तत्स्वसदनाभिभवं निरीक्ष्य चक्षुश्रवासमसरस्तदमृश्यमाणः। तं प्रेक्षणीय सुकुमारघनावदातं श्रीवत्सपीतवशनं स्मितसुन्दरास्यं क्रीडन्तमप्रतिभयं कमलोदराङ्घ्रिं सन्दृश्यमर्मशुरुषा भुजया चछादः। तं नागभोगपरवीतमदृष्टचेष्टम् आलोक्य तत्प्रियसखा पशुपाभ्रशार्ताः। कृष्णेऽर्पितात्मसुहृदर्थकलत्रकामा दुःखानुशोकभयमूढधियो निपेतुः। गावो वृषावत्स्तर्यः क्रन्दमानासु दुःखिताः कृष्णे न्यस्ते क्षणाभीता रुदत्य इव तस्थिरे। अथ व्रजे महोत्पाता स्त्रीविधा यति दारुणाः उत्पेतुर्भुवि दिव्यात्मन् आसन्न भयशंसिनः। तानालक्ष्य भयोद्विग्ना गोपानन्दपुरोगमाः विना रामेण गा कृष्णं ज्ञात्वा चारयितुं गतम्। तैर्दुर्निमित्तैर्निधनं मत्वा प्राप्तमतद्विदः तत्प्राणास्तन्मनस्कास्ते दुःखशोकभयातुराः। आबालवृद्धवनिताः सर्विङ्गप्रसुवृत्तयः निर्जग्मुर्गोकुलाद्दीनाः कृष्णदर्शनलालसाः। तांस्तथा कातरान् वीक्ष्य भगवान् माधवो बलः रहस्य किञ्चनोवाच प्रभावज्ञोऽनुजस्य सः। तेन्वेषमाणा दयितं कृष्णं सूचितया पदैः भगवल्लक्षणैर्जग्मुः पदव्या यमुनातटं। ते तत्र तत्राब्जयवाङ्कुशासने ध्वजोपपन्नानि पदानि विश्पतेः। मार्गे गवामन्यपदान्तरान्तरे निरीक्ष्यमाणा ययुरङ्गसत्वराः। अन्तर्हृदे भुजगभोगपरीतमारात् कृष्णं निरीहमुपलभ्य जलाशयान्ते। गोपांश्च मूढधिषणान् परितः पशूंश्च सङ्क्रन्दतः परमकश्मलमापुरार्ताः। गोप्योऽनुरक्तमनसो भगवत्यनन्ते
तत्सौहृदस्मितविलोकगिरस्मरन्त्यः ग्रस्ते हि न प्रियतमे मृषदुःखतप्ता शून्यं प्रियव्यतिहृदं ददशुस्त्रिलोकं ता कृष्णमातरमपत्यमनुप्रविष्टां तुल्यव्यथा समनुगृह्य शुचश्नवन्त्यः तास्ता व्रजप्रियकथा कथयन्त्य आसन् कृष्णाननेर्पितदृशो मृतकप्रतीकाः कृष्णप्राणान् निर्वशतो नन्दादीन् वीक्षतं हृदं प्रत्यषेधत्स भगवान् रामः कृष्णानुभाववेत् इत्थं स्वगोकुलमनन्यगतिं निरीक्ष्य सस्त्रीकुमारमतिदुःखितमात्महेतोः आज्ञाय मृत्यपदवीम् अनुवर्तमानः स्थित्वा मुहूर्तमुदतिष्ठदुरङ्गबन्धात् तत्प्रथ्यमानवपुषा व्यथितात्मभोग त्यक्तोन्नमय्य कुपितः स्वफलान् भुजङ्गः तस्थौ श्वसनरन्ध्रविशाम्बरीश स्तब्धे क्षणोल्मुखमुखो हरिमीक्षमाणः तं जिह्वया द्विशिखया परिलेलिहानं द्वेषकणीयति करालविषाग्निदृष्टिं क्रीडन्नमुं परिससार यथा खगेन्द्रो बभ्रामशोऽप्यवसरं प्रशमीक्षमाणः एवं परिभ्रमहतौ जसमुन्नतांश मानम्य तत्प्रथुशिरस्वधिरूढ आद्यः तन्मूर्धरत्ननिकरस्पर्शातिताम्र पादाम्बुजोऽखिलकलादिगुरुर्ननर्त तं नर्तमुद्यतमवेक्ष्य तदा तदीय गन्धर्वसिद्धसुरचारणदेववद्वः प्रीत्या मृदङ्गपणवानकवाद्यगीत पुष्पोपहारनुतिभिः सहसोपसेदुः यदि यशिरो न नमतेऽङ्गशतैकशीर्ष्ण स्तत्तन्ममर्दखरदण्डधरोऽङ्घ्रिपातैः क्षीणायुषो भ्रमत उल्बणमास्यतोषं नस्तोवमन् परमकश्मलमापनागः तस्याक्षिभिर्गरलमुद्वमतः शिरस्सु यद्यसमुन्नमति निःश्वसतोरुसोच्चैः नृत्यन् पदानुमयन् दमयां बभूव पुष्पैः प्रपूजित इवेह पुमान् पुराणः तच्चित्रताण्डवविरुग्णफणातपत्रो रक्तं मुखैरुरुबमन्नपभग्नगात्रः स्मृत्वा चराचरगुरुं पुरुषं पुराणं नारायणं तमरणं मनसा जगाम कृष्णस्य गर्वजगतोऽतिभरावसन्नं प्राश्निर्प्रहारपरिरुग्णफणातपत्रं दृष्ट्वा हिमाद्यमुपसेदुरमुष्य पत्न्या आर्ताश्लषद्वशनभूषणकेशवन्धाः तास्तं सुविघ्नमनसोऽथ पुरस्कृतार्भा कायं निधाय भुवि भूतपतिं प्रणेमुः साध्वक्रताञ्जलिपुटा शमलस्य भर्तुर्मोक्षेप्सव शरणदं शरणं प्रपन्नाः नागपत्न्य ऊचुः न्यायो हि दण्डकृतकिल्बिषेऽस्मिन् स्तवावतारखलनिग्रहाय रिपोसुतानामपि तुल्यदृष्टेर्धत्सेदमं फलमेवानुशंसन् अनुग्रहोऽयं भवतः क्रतो हि नो दण्डोषतां ते खलु कल्मषापः यद्दण्डशूकत्वममुष्य देहिनः क्रोधोऽपि तेऽनुग्रह एव सम्मतः तपःश्रुतप्तं किमनेन पूर्वं निरस्तमानेन च मानदेन धर्मोऽर्थवा सर्वजनानुकम्पया यतो भवांस्तोष्यति सर्वजीवः कस्यानुभावोऽस्य न देव विद्महे तवाङ्घ्रिरेणुस्पर्शाधिकारः यद्वाञ्छया शीर्ललनाचरत्तपो
विहाय कामान् सुचिरं धतव्रता। न नाकपृष्ठं न च सार्वभौमं न पारमेष्टं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा वाञ्छन्ति यत्पादरजप्रपन्नाः। तदेष नाथापदुरापमन्यै स्तमोजनिः क्रोधवशोऽप्यहीशः संसारचक्रे भ्रमतः शरीरिणो यदिच्छतः स्याद्विभवः समक्षः। नमस्तुभ्यं भगवते पुरुषाय महात्मने भूतावासाय भूताय पराय परमात्मने ज्ञानविज्ञाननिधये ब्रह्मणे दन्तशक्तये अगुणाय विकाराय नमस्ते प्राकृताय च कालाय कालनाभाय कालावयवसाक्षिणे विश्वाय तदुपदृष्टे तत्कृते विश्वहेतवे भूतमात्रेन्द्रियप्राण मनोबुद्ध्याशयात्मने त्रिगुणेनाभिमानेन गूढस्वात्मानुभूतये नमोऽनन्ताय सूक्ष्माय कूटस्थाय विपश्चिते नानावादानुरोधाय वाच्यवाचकशक्तये नमः प्रमाणमूलाय कवये शास्त्रयोनये प्रवक्ताय निवृत्ताय निगमाय नमो नमः। नमः कृष्णाय रामाय वसुदेवसुताय च प्रद्युम्नाय निरुद्धाय सात्वतां पतये नमः। नमो गुणप्रदीपाय गुणात्मच्छादनाय च गुणवृत्त्युपलक्ष्याय गुणदृष्टे स्वसंविदे अव्याकृतविहाराय सर्वव्याकृतसिद्धये ऋषिकेश नमस्तेस्तु मुनये मौनशालिने परावरगतिज्ञाय सर्वाध्यक्षाय ते नमः। अविश्वाय च विश्वाय तद्द्रष्टेश्च च हेतवे त्वं ह्यस्य जन्मस्थितिसंयमान् प्रभो गुणैरनीहो कृतकालशक्तिधृक् तत्तत्स्वभावान् प्रतिबोधयन् सतः समीक्षया मोघविहार ईहसे तस्यैव ते मुस्तनवस्त्रिलोक्यां शान्ता अशान्ता उत मूढयोनयः शान्ता प्रियास्ते यधुना वितुंसतां स्थातुष्यते धर्मपरीप्सये हतः अपराधशकृद्भर्ता षोडव्यः स्वप्रजाकृतः क्षन्तुमर्हसि शान्तात्मन् मूढस्य त्वामजानतः अनुग्रहीष्व भगवन् प्राणांस्तत्यजति पन्नगः स्त्रीणां न साधुशोच्यानां पतिप्राणप्रदीयतां विदेहि ते किङ्करीणाम् अनुष्ठेयं तवाज्ञया यश्रद्धयानुतिष्ठन् वै मुच्यते सर्वतो भयात्। श्रीशुक उवाच इत्थं स नागपत्नीभिर्भगवान् समभिष्टुतः मूर्छितं भग्नशिरसं विससर्जाङ्घ्रिकुट्टनैः प्रतिलब्धेन्द्रियप्राणः कालीयः शनकैर्हरिं रक्षासमुच्छवसन्दीनः कृष्णं प्राह कृताञ्जलिः। काल्य उवाच द्वयं खलासहोत्पत्त्या तामसादीर्घमन्यवः स्वभावो दुस्त्यजो नाथ लोकानां यदसद्ग्रह त्वया सृष्टमिदं विश्वं धातर्गुणविसर्जनं नानास्वभाववीर्योजो योनिबीजाशयाकृति द्वयं च तत्र भगवन् सर्पाजातिर्युमन्यवः कथं त्याज्यामस्त्वन्मायां द्युस्त्यजां मोहिता स्वयं भवान् हि कारणं तत्र सर्वज्ञो जगदीश्वरः अनुग्रहं निग्रहं वा मन्यसे तद्विदेहिनः। श्रीशुक उवाच इत्याकर्ण्यवच प्राह भगवान् कार्यमानुष नात्र स्थेयं त्वया सर्प समुद्रं याहि माचिरं स्वज्ञात्यपत्यदाराढ्यो यो नृभिर्भुज्यतां नदी य एतत्संस्मरेन्मृत्यस्तुभ्यं मदनुशासनं कीर्तयन्नुभयो सन्ध्योर्न युष्मद्भयमाप्नुयात् योऽस्मिन्
स्नात्वा मदा क्रीडे देवांस्निस्त्रप्यतेर्जलैः उपोष्य मां स्मरन्नर्चेत् सर्वपापैः प्रमुच्यते द्वीपं रमणकं हित्वा हृदमेतम् उपाश्रितः यद्भया स सुपर्णस्त्वां नाद्यान्मत्पादलाञ्छितं श्रीशुक उवाच एवमुक्तो भगवता कृष्णेनाद्भुतकर्मणा तं पूजयामास मुदा नागपत्न्यश्च सादरं दिव्याम्बरश्रगन्मणिभिः परार्घ्यैरपि भूषणैः दिव्यगन्धानुलेपैश्च महत्योत्पलमालया पूजयित्वा जगन्नाथं प्रसाद्य गरुणध्वजं ततः प्रीतोऽभ्यनुज्ञातः परिक्रम्याभिवन्द्यतं सकलत्र सुहत्पुत्रो द्वीपमब्धेर्जगामः तदैव सामृतजला यमुना निर्विषाभवत् अनुग्रहात् भगवतः क्रीडामानुषरूपिणः। जय जय स्वस्ति। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे काल्यमोक्षणं नाम षोडशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।